श्रीराम समर्थ। गुरुर्ब्रह्मा गुरुर्विष्णू गुरुर्देवो महेश्वरः, गुरुः साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। जानकी जीवन स्मरण जय जय राम, सद्गुरुनाथ महाराज की जय। श्रीराम समर्थ। श्रीराम हृदयम्। यः पृथ्वीभरवारणाय दिविजै सम्प्रार्थितश्चिन्मयः, सञ्जातः पृथिवीतले रविकुले मायामनुष्यो व्ययः। निश्चक्रं हतराक्षसः पुनरगाद् ब्रह्मत्वमाद्यं स्थिरां, कीर्तिं पापहरां विधाय जगतां तं जानकीशं भजे। विश्वोद्भवस्थितिलयादिषु हेतुमेकं मायाश्रयं विगतमायमचिन्त्य मूर्तिम् आनन्दसान्द्रममलं निजबोधरूपं, सीतापतिं विदितत्वमहं नमामि। पठन्ति ये नित्यमनन्यचेतसा, शृण्वन्ति चाध्यात्मिकसंज्ञितं शुभं। रामायणं सर्वपुराणसम्मतं, निर्धूतपापा हरिमेव यान्ति ते। अध्यात्मरामायणमेव नित्यं पठेद्यदि चेद्भवबन्धमुक्तिं। गवां सहस्रायुतकोटिदानात् फलं लभेद्यः शृणुयात् स नित्यं। पुरारिगिरिसम्भूता श्रीरामार्णवसङ्गता, अध्यात्मरामगङ्गेयं पुनातिभुवनत्रयम्। कैलासाग्रे कदाचिद्रविशतविमले मन्दिरे रत्नपीठे, संविष्टं ध्याननिष्ठं त्रिनयनमभयं सेवितं सिद्धसङ्घैः। देवी वामाङ्कसंस्था गिरिवरतनया, पार्वती भक्तिनम्रा प्राहेदन्देवमीशं सकलमलहरं वाक्यमानन्दकन्दम्। पार्वत्युवाच नमोऽस्तु ते देवजगन्निवास, सर्वात्मदृक्त्वं परमेश्वरोऽसि। पृच्छामि तत्त्वं पुरुषोत्तमस्य, सनातनत्वं च सनातनोऽसि। गोप्यैरदत्यन्तमनन्यवाच्यं वदन्ति भक्तेषु महानुभावाः। तदप्यहोहं तव देवभक्ता, प्रियोऽसि मे त्वं वदयत्तु पृष्ठम्। ज्ञानं सविज्ञानमथानुभक्ति, वैराग्ययुक्तं च मितं विभास्वत्। जानाम्यहं योषिदपि त्वदुक्त्वं, यथा तथा ब्रूहि तरन्ति येन। पृच्छामि चान्यच्च परं रहस्यं, तदेव चाग्रे वद वारिजाक्ष। श्रीरामचन्द्रेऽखिललोकसारे, भक्तिरदृढा नौर्भवति प्रसिद्धा। भक्तिप्रसिद्धा भवमोक्षणाय, नान्यततः साधनमस्ति किञ्चित्। तथापि हृत्संशयबन्धनं मे विभेत्तुमर्हस्यमलोक्तिभिस्त्वं। वदन्ति रामं परमेकमाद्यं, निरस्तमाया गुणसम्प्रवाहं। भजन्ति चाहरनिशमप्रमत्तः, परं पदं यान्ति तथैव सिद्धाः। वदन्ति केचित् परमोऽपि रामः, स्वाविद्यया संहृतमात्मसंज्ञं। जानाति नात्मानमतः परेण, सम्बोधितो वेदपरात्मतत्त्वं। यदि स्म जानाति कुतो विलापः, सीताकृतेनेन कृतः परेण। जानाति नैवं यदि केन सेव्यः, समो हि सर्वैरपि जीवजातैः। अत्रोत्तरं किं विदितं भवद्भिस्तद्ब्रूत मे संशयभेदिवाक्यम्। श्रीमहादेववाच धन्यासि भक्तासि परात्मनस्त्वं, यज्ञातुमिच्छा तव रामतत्त्वं। पुराणकेनाप्यभिचोदितोऽहं, वक्तुं रहस्यं परमं निगूढं। त्वयाद्य भक्त्या परिणोदितोऽहं, वक्षे नमस्कृत्य रघुत्तमन्ते। रामः परात्मा प्रकृतेरनादि, आनन्द एकः पुरुषोत्तमो हि।
स्वमायया कृत्स्नमिदं हि सृष्ट्वा नभो वदन्तर्बहिरास्थितो यः सर्वान्तरस्थोऽपि निगूढात्मा स्वमायया सृष्टमिदं विचष्टे जगन्ति नित्यं परितो भ्रमन्ति यत्सन्निधौ चुम्बकलोहवद्धि एतन्न जानन्ति विमूढचित्तः स्वाविद्यया संवृतमानसाये स्वाज्ञानमप्यात्मनि शुद्धबुद्धे स्वारोपयन्ति निरस्तमाये संसारमेवानुसरन्ति ते वै पुत्रादिसक्तः पुरुकर्मयुक्ताः जानन्ति नैवं हृदये स्थितं वै चामीकरं कण्ठगतं यथा ज्ञाः यथा प्रकाशो न तु विद्यतेरवौ ज्योतिस्वभावे परमेश्वरे तथा विशुद्धविज्ञानघने रघुत्तमे विद्या कथं स्यात् परतः परात्मनि यथा हि चाक्ष्णा भ्रमता गृहादिकं विनष्टदृष्टैर्भ्रमतीव दृश्यते तथैव देहेन्द्रियकर्तुरात्मनः कृतं परेध्यस्य जनो विमुह्यति नाहो न रात्रिः सवितुर्यथा भवेत् प्रकाशरूपा व्यभिचारतः क्वचित् ज्ञानं तथा ज्ञानमिदं द्वयं हरौ रामे कथं स्थास्यति शुद्धचिद्घने तस्मात् परानन्दमये रघुत्तमे विज्ञानरूपे हि न विद्यते तमः अज्ञानसाक्षिण्यरविन्दलोचने मायाश्रयत्वान्न हि मोहकारिणम् अत्र ते कथयिष्यामि रहस्यमपि दुर्लभं सीताराममरुत्सूनु संवादं मोक्षसाधनं पुरा रामायणे रामो रावणं देवकण्टकं हत्वा रणेरणश्लाघी सपुत्रबलवाहनं सीतया सह सुग्रीवलक्ष्मणाभ्यां समन्वितः अयोध्यामगमद्रामो हनुमत्प्रमुखर्वृतः अभिषिक्तः परिवृतो वसिष्ठाद्यैर्महात्मभिः सिंहासने समासीनः कोटिसूर्यसमप्रभः दृष्ट्वा तदा हनुमन्तं प्राञ्जलिं पुरतः स्थितं कृतकार्यं निराकाङ्क्षन् ज्ञानापेक्षां महामतिं रामसीतामुवाचेदं ब्रूहि तत्त्वं हनुमते निष्कल्मषोऽयं ज्ञानस्य पात्रन्नौ नित्यभक्तिमान् तथेति जानकी प्राह तत्त्वं रामस्य निश्चितं हनुमते प्रपन्नाय सीतालोकविमोहिनी श्रीसीतोवाच रामं विद्धिं परं ब्रह्म सच्चिदानन्दमद्वयं सर्वोपाधिविनिर्मुक्तं सत्तामात्रमगोचरम् आनन्दं निर्मलं शान्तं निर्विकारं निरञ्जनं सर्वव्यापिन्मात्मानं स्वप्रकाशमकल्मषं मां विद्धि मूलप्रकृतिं सर्गस्थित्यन्तकारिणीं तस्य सन्निधिमात्रेण सृजामीदमतन्द्रिता तत्सान्निध्यान्मया सृष्टं तस्मिन्नारोप्यते बुधैः अयोध्यानगरे जन्म रघुवंशेति निर्मले विश्वामित्रसहायत्वं मखसंरक्षणं तथा अहिल्याशापशमनं चापभङ्गो महेशितुः मत्पाणिग्रहणं पश्चात् भार्गवस्य मदक्षयः अयोध्यानगरे वासो मया 12 वार्षिकः दण्डकारण्यगमनं विराधवध एव च मायामारीचमरणं मायासीतारतिस्तथा जटायुषो मोक्षलाभः कबन्धश्च तथैव च शबर्यापूजनं पश्चात् सुग्रीवेण समागमः वालिनश्च वधः पश्चात् सीतान्वेषणमेव च सेतुबन्धश्च जलधौ लङ्कायाश्च निरोधनं रावणस्य वधो युद्धे सपुत्रस्य दुरात्मनः विभीषणे राज्यदानं पुष्पकेण मया सह अयोध्यागमनं पश्चात् राज्ये रामाभिषेचनम् एवमादीनि कर्माणि मयैवाचरितान्यपि
आरोपयन्ति रामेऽस्मिन् निर्विकारेऽखिलात्मनि। रामो न गच्छति न तिष्ठति नानुशोचत्याकाङ्क्षते त्यजति नोऽन्करोति किञ्चित्। आनन्दमूर्तिरचलः परिणामहीनो मायागुणानुगतो हि तथा विभाति। श्रीमहादेव उवाच ततो रामः स्वयं प्राह हनुमन्तमुपस्थितं शृणु तत्त्वं प्रवक्ष्यामि आत्मानात्मपरात्मनाम्। आकाशस्य यथा भेदस्त्रिविधौ दृश्यते महान् जलाशये महाकाशस्तदवच्छिन्न एव हि प्रतिबिम्बाख्यमपरं दृश्यते त्रिविधं नभः। बुद्ध्यवच्छिन्न चैतन्यमेकं पूर्णमथा परम् आभासस्वपरं बिम्बभूतमेव त्रिधा चितिः। साभासबुद्धे कर्तृत्वमविच्छिन्ने विकारिणि साक्षिण्यारोप्यते भ्रान्त्या जीवत्वं च तथा बुधैः। आभासस्तु मृषा बुद्धिरविद्या कार्यमुच्यते अविच्छिन्नं तु तद्ब्रह्म विच्छेदस्तु विकल्पतः। अवच्छिन्नस्य पूर्णेन हेकत्वं प्रतिपाद्यते तत्त्वमस्यादिवाक्यैश्च साभासस्याहमस्तथा। ऐक्यज्ञानं यदोत्पन्नं महावाक्येन चात्मनोः तदा विद्या स्वकार्यैश्च नश्यत्येव न संशयः। एतद्विज्ञाय मद्भक्तो मद्भावायोपपद्यते मद्भक्तिविमुखानां हि शास्त्रगरतेषु मुह्यताम्। न ज्ञानं न च मोक्षस्य तेषां जन्मशतैरपि। इदं रहस्यं हृदयं ममात्मनो मय्यैव साक्षात् कथितं तवानघ। मद्भक्तिहीनाय शठाय न त्वया दातव्यमैन्द्रादपि राज्यतोऽधिकम्। श्रीमहादेव उवाच एतत्ते भीतं देवी श्रीरामहृदयं मया अतिगुह्यतमं हृद्यं पवित्रं पापशोधनं। साक्षाद् रामेण कथितं सर्ववेदान्तसङ्ग्रहं यः पठेत् सततं भक्त्या स मुक्तो नात्र संशयः। ब्रह्महत्यादिपापानि बहुजन्मार्जितान्यपि नश्यन्तेव न सन्देहो रामस्य वचनं यथा। योऽतिभ्रष्टोऽति पापी परधनपरदारेषु नित्योद्यतो वा स्तेयी ब्रह्मज्ञमाता पितृवधनिरतो योगिवृन्दापकारी यः सम्पूज्याभिरामं पठति च हृदयं रामचन्द्रस्य भक्त्या योगीन्द्रैलभ्यलभ्यं पदमिह लभते सर्वदेवैः पूज्यम्। इति श्रीमदध्यात्मरामायणे बालकाण्डे उमामहेश्वरसंवादे श्रीरामहृदयं नाम प्रथमः सर्गः। श्रीसीतारामचन्द्रार्पणमस्तु। हरये नमः। सद्गुरुनाथ महाराज की जय।